हंसाय विद्महे महाहंसाय धीमहि तन्नो हंस प्रचोदयात्। हरि ओम्। ॐ श्री तुलस्य विघ्नाय विष्णुप्रियाय च धीमहि तन्नो वृन्दा प्रचोदयात्। हरि ओम्। ॐ वृषभानुजाय च विद्महे कृष्णप्रियाय च धीमहि तन्नो राधा प्रचोदयात्। हरि ओम्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्। हरि ओम्। त्र्यम्बकं त्वां गणपतिं हवामहे कविं कवीनाम् उपमस्त्रवस्त्रवं ज्येष्ठराजं ब्रह्मणास्पदः आनुक्षिण्वेन्दुदीर्षिः दसादनं प्राणो देवी सरस्वती वादिनीमतिः दीनं पित्राय वधूः गणेशाय नमः सरस्वते नमः श्रीगुरुभ्यो नमः। हरि ओम्। Thank you, every. ॐ योपं पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमाभां पुष्पवान् प्रजावान् पशुमान् भवति यो एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापम् आयतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति यो एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा आपम् आयतनम् आयतनवान् भवति यो वायुरायतनं वेद आयतनवान् भवति आपो वै वायुरायतनम् आयतनवान् भवति यो एवं वेद योपामायतनं वेद आयतनवान् भवति योपं पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति यो एवं वेद योपामायतनं वेद आयतनवान् भवति आसो वै तपतम् आयतनं वेद आयतनवति यो मुष्यः तपत आयतनं वेद आयतनवति आपो वक्षतपत आयतनम् आयतनवान् भवति यो एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपम् आयतनम् आयतनवान् भवति यश्चन्द्रमासा आयतनं वेद आयतनवान् भवति आयतनवान् भवति यो एवं वेद योपामायतनं वेद आयतनवति योपं पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति योपं पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति नक्षत्राणि वा अपम् आयतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति यो एवं वेद योपामायतनं वेद आयतनवान् भवति ॐ योपं पुष्पं वेद पुष्पवान् सुमान् भवति ॐ तद्ब्रह्म
ॐ तद्वायु ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्श्रवम् ॐ तत्पुराय नमः ॐ राजाय परसायिने नमो मायम्बै वर्णाय कुमाहे कामे कमानकमकम यमहायं कामेरो वै सावनो ददातु कुबेराय वै सवनाय महाराजाय नमः यो वेदादाौ परप्रकोटो वदन्ते च प्रतिष्ठिताय तस्य प्रकृतिलिङ्गस्यः पराः स महामहेश्वराः ॐ श्री शिवाय सुब्रह्मण्यस्वामिने नमः वेदाक्तो मन्त्रपुष्पाञ्जलिं समर्पयामि त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या एव सर्वं मम एव देव कायेन वाचो मनसेन्द्रियर्वा भूत्वा त्वन्नाभो प्रकृति कारुण्यजस्य सकलं पर नारायणाते शकामि श्रीमन्नारायणाते समर्पयामि श्रीमन्नारायणाते समर्पयामि नाथ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते अशतो मा सद्गमयः तमसो मा ज्योतिर्गमयः अमृतं गमाय लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु सुखिनो भवन्तु शांति श्री गणेश महाराज की जय। गणेश महाराज अब ऐसे शिकवे हाँ अब ऐसे